ॐ श्री महागणाधिपते नमः ॐ श्रीगुरुभ्यो नमः हरिः स्तोत्रम् ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मात् ओङ्काराय नमो नमः ॐ नमन्ति मुनयः सर्वे नमन्त्यप्सरसाङ्गनाः नरानामादिनकाराय नमो नमः ॐ महादेव महादेवमहात्मानं महाध्यानपरायणम् महापापहरं देवं मकाराय नमो नमः ॐ सिं शिवं शान्तं शिवाकारं शिवानुग्रहकारणं शिवमेकपरं नित्यं सिकाराय नमो नमः वाम वाहनं वृषभोयस्य वासुकिः कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः ॐ यं यकारे संस्थितो देवो यकारं परमं शुभं यं नित्यं परमानन्दं यकारायणमो नमः यः क्षीराम्बुदिमन्दनोद्भव महालाहलं भीकरम् दृष्ट्वा तत्र पलायताः सम्प्रीत्वा विस्वाधिकं विश्वाधिकं शङ्करं सेव्येनत्सकलापदां हरिहरन् कैलासवासी विभुः षडक्षरमिदं स्तोत्रं यपटेत् शिवसन्निधौ तस्य मृत्युभयम् नास्ति ह्यपमृत्युभयं कुतः यत्कृतत्यन्तन्न कृत्यं यदकृत्यं कृत्यं कृत्यवत्तदाचरितम् उभयोः प्रायश्चित्तं शिव तव नामाक्षरद्वयोच्चरितं शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा నిరంతరం శివ ఫలశివడక్షరీ స్తోత్రాన్ని పఠించడం వల్ల చేయకూడని పనులు చేయడం వలన చేయవలసిన పనులు చేయకపోవడం వలన కలిగే సమస్త పాపాలు తొలగిపోతాయి శివ బిందు సంయుక్తం नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मात् ओङ्काराय नमो नमः ॐ नम् नमन्ति मुनयः सर्वे नमन्त्यप्सरसाङ्गनाः नकाराय नमो नमः ॐ मं महादेवमहात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः ॐ सिं शिवं शान्तं शिवाकारं शिवानुग्रहकारणम् शिवमेकपरं नित्यं सिकाराय नमो नमः ॐ वां वाहनं वृषभोजस्य वासुकिः कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः ॐ यम् यकारे संस्थितो देवो यकारं परमं शुभं यं नित्यं परमानन्दं यकारायणमो नमः यः क्षीराम्बुदिमन्दनोद्भव महालाहलं भीकरम् दृष्ट्वा तत्र पलायता सुरगणान्नारायणादिस्तदा सम्प्रीत्वा परिपालयज्जगदिदं विश्वाधिकं शङ्करं सेव्येनत्सकलापदां हरिहरन् कैलासवासी विभुः षडक्षरमिदं स्तोत्रम् यपटेत् सन्निधौ तस्य मृत्युभयं नास्ति ह्यपमृत्युभयं कुतः यत्कृतत्यन्तन्न कृत्यं यदकृत्यं कृत्यवत्तदाचरितम् उभयोः प्रायश्चित्तं शिव तव नामाक्षरद्वयोच्चरितं शिव शिवेति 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 वा భవేతి హరేతి హరేతి నిరంతరం ఫలశ్రుతి శివ షడక్షరి స్తోత్రాన్ని పఠించడం వల్ల చేయకూడని పనులు చేయడం వలన చేయవలసిన పనులు చేయకపోవడం వలన కలిగే సమస్త పాపాలు తొలగిపోతాయి नमः शिवाय च नमः शिवाय नमो नारायणाय